प्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेशितां भस्मवर्णां स्वामिहोमर्पये सृजं चन्द्रां प्रभातां यदसा ज्वलन्तीं सृजं लोके देवदुष्टमुदारां पद्मिनी शरणमहं प्रपद्ये लक्ष्मीर्मे लक्ष्मीर्हां प्रणे आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तवभक्तो नविवः तस्य बलानि नवनन्दराज धराज दभाज अलक्ष्मीः उभयदुमां देवं हृद्यं ददातु मे सुद्विभागावलां देवां पुंसां हरिजनीं प्रियधां गजाः धस्तमेन प्रजाभूता मयिषं नवगर्धमाः श्रियं वादय मे पुणे आदरं भद्ममे विषदेवी मातरं श्रियं वादय मे यस्मिन्निङ्घणां भद्ममालिनीं चन्द्रावेदो महावः आद्रां पुष्करिणीं पुष्टिं स्वर्णामेव मालिनीं सूर्ये भस्मे भस्महस्ते भस्मानने भस्मधराधार्ये ॐ महादेवी च विद्महे विष्णुपत्नी च धीमहि ॐ सन्नो मित्रश्चं वरुणः तन्नो भवत्पर्यमाः तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुर्वक्रमाः नमो ब्रह्मणे नमस्ते